Welcome to Keli Manasollasa, a channel dedicated to mental health and well-being, brought to you by the Department of Manas Roga Aiva Manovignana. चारु कुङ्कुमोपेत चन्दनानुचर्चिताय हारकटकशोभिताय भूरिमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुजनचित्तकामिताय सुभगमङ्गलम् रामदास मृदुलहृदय तामरसनिवासाय स्वामि भद्रगिरिवराय दिव्यमङ्गलम् चारु कुङ्कुमोपेत चन्दनानुचर्चिताय हारकटकशोभिताय भूरिमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुजनचित्तकामिताय सुभगमङ्गलम् रामदास मृदुलहृदय तामरसनिवासाय स्वामि भद्रगिरिवराय दिव्यमङ्गलम् चारु कुङ्कुमोपेत चन्दनानुचर्चिताय हारकटकशोभिताय भूरिमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुजनचित्तकामिताय सुभगमङ्गलम् रामदास मृदुलहृदय तामरसनिवासाय स्वामि भद्रगिरिवराय दिव्यमङ्गलम् चारु कुङ्कुमोपेत चन्दनानुचर्चिताय हारकटकशोभिताय भूरिमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुजनचित्तकामिताय सुभगमङ्गलम् रामदास मृदुलहृदय तामरसनिवासाय स्वामि भद्रगिरिवराय दिव्यमङ्गलम् चारु कुङ्कुमोपेत चन्दनानुचर्चिताय हारकटकशोभिताय भूरिमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुजनचित्तकामिताय सुभगमङ्गलम् रामदास मृदुलहृदय तामरसनिवासाय स्वामि भद्रगिरिवराय दिव्यमङ्गलम् चारु कुङ्कुमोपेत चन्दनानुचर्चिताय हारकटकशोभिताय भूरिमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुजनचित्तकामिताय सुभगमङ्गलम् रामदास मृदुलहृदय तामरसनिवासाय स्वामि भद्रगिरिवराय दिव्यमङ्गलम् चारु कुङ्कुमोपेत चन्दनानुचर्चिताय हारकटकशोभिताय